अथ 47 सर्गः। दर्शनार्थम् तु वैदेह्याः सर्वतः कपिकुञ्जराः व्यादिष्टाः कपिराजेन यथोक्तम् जग्मुरञ्जसा। ते सरांसि सरित्कक्षानाकाशम् नगराणि च नदीदुर्गांस्तथा देशान् विचिन्वन्ति समन्ततः। सुग्रीवेण समाख्याताः सर्वे वानरयूथपाः तत्र देशान् विचिन्वन्ति सशैलवनकाननान्। विचित्य दिवसम् सर्वे सीताधिगमने धृताः समायान्ति स्म मेदिन्याम् निशाकालेषु वानराः। सर्वर्तुकांश्च देशेषु वानराः सफलद्रुमान् आसाद्य रजनीम् शय्याम् चक्रुः सर्वेष्वः सुते। तदहः प्रथमम् कृत्वा मासे प्रस्रवणम् गताः कपिराजेन सङ्गम्य निराशाः कपिकुञ्जराः। विचित्य तु दिशम् पूर्वाम् यथोक्ताम् सचिवैः सह अदृष्ट्वा विनतः सीतामाजगाम महाबलः। दिशमप्युत्तराम् सर्वाम् विविच्य स महाकपिः आगतः सह सैन्येन भीतः शतबलिस्तदा। सुषेणः पश्चिमामाशाम् विविच्य सह वानरैः समेत्य मासे पूर्णे तु सुग्रीवमुपचक्रमे। तम् प्रस्रवणपृष्ठस्थम् समासाद्याभिवाद्य च आसीनम् सह रामेण सुग्रीवमिदमब्रुवन्। विचिताः पर्वताः सर्वे वनानि गहनानि च निम्नगाः सागरान्ताश्च सर्वे जनपदाश्च ये गुहाश्च विचिताः सर्वायाश्च ते परिकीर्तिताः। विचिताश्च महागुल्मा लता विततसन्तताः गहनेषु च देशेषु दुर्गेषु विषमेषु च सत्त्वान्यतिप्रमाणानि विचितानि हतानि च। ये चैव गहना देशा विचितास्ते पुनः पुनः उदारसत्त्वाभिजनो हनूमान् समैथिलीम् न्यास्यति वानरेन्द्र। दिशन्तु यामेव गता तु सीता तामास्थितो वायुसुतो हनूमान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 47 सर्गः।